काशीविश्वनादाष्टकं गङ्गातरङ्गरमणीय चाकलापं गौरी निरन्तरविभूषित वामभागं नारायणं प्रियमनङ्गमदापहारम् वाराणसी पुरपदी भज विश्वनाथं वागीश विष्णु वागीशविष्णुसुरसेविता पादप वामेन विग्रह वरेन कलत्रवंतं वारनासी पुरपदेवज विश्वनादं। भूतादी पगुजग पूशन भूशितांगं। व्याग्राजिनांबरं दरजटिलं त्रिनेत्रं। पाशांकुषावय वरप्रदशूल पुरपति बजे विश्वनादम् सीतां सुशोभित किरीट विराजमानं बालेक्षणातल विशोणित पञ्चबाणम् नागाधिपरचित बासुरकर्णपुरम् वारणासी पुरपते भज विश्वनादम् नागान्त नुज पुङ्गव पन्नगानां धवनालमरणशोकजराटवीनां वाराणासी पुरपते भज विश्वनादम् तेजोमयं सगुण निर्गुणमद्वितीयम् आनन्दकन्दमपराजितमप्रमेयम् नागात्मकं सकलनिष्कलात्मरूपं वारणासीपुरपते भज विश्वनादम् आशा विहाय परिहृत्य परिष्य निन्दां पापेरदि सुनिवार्य मनस्य मदो अदयावृतकमलमद्य परेषां वारणासीपुरपते भज विश्वनादम् गादिदोषरहित स्वजनानुरागम् वैराग्यशान्तिनिलय गिरिजा सहायम् माधुर्यधैर्य सुभ्याङ्गकरलापि रामम् पुरपते भज विश्वनादम् वारासीपुरपतेस्तवणं शिवस्या व्याख्यतम् अष्टकम् इदं पठेत् मनुष्य विद्यां श्रियविपुलसौख्यमनन्तकीर्तिम् सम्प्राप्य देवनिलये लभ्यते च मोक्षं विश्वनादाश्च कम्मिदं पुण्यं या पटेह शिवसन्निधौ शिवलोकमवाप्नौ ते शिवेन सह मोदते ॐ नमः शिवाय नमः